वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। इतः पूर्वम् अस्माभिः विविधानि सूत्राणि आलोचितानि। तेषां सूत्राणां लेखनम् अर्थविस्तारः इत्यादिकं कृतं। लघुसिद्धान्तकौमुदी इति ग्रन्थे किं लिखितमस्ति इति किञ्चित् पुस्तकशः द्रष्टव्यं भवति। तस्मात् तत्रत्याः पङ्क्तयः पठनीयाः। एवञ्च यदि किमपि अवशिष्टम् अथवा वक्तव्यं तद्वयं पश्यामः। किञ्चित् अर्थविवरणं कृत्वा अग्रे गच्छामः। तदर्थं तावत् ग्रन्थावलोकनं कर्तव्यम्। अत्रायं ग्रन्थः लघुसिद्धान्ति लघुसिद्धान्तकौमुदी नामकः। तत्र सर्वादौ मङ्गलाचरणं वर्तते। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। अत्र वरदराजाचार्यः कश्चित् विद्वान् लघुसिद्धान्तकौमुदी नामकं ग्रन्थं प्रणयति, रचयति। तत्र सर्वादौ एवम् एकं श्लोकं लिखति। अयं श्लोकः मङ्गलाचरणम् इति उच्यते। मङ्गलाचरणम् अर्थात् तथा इष्टस्मरणं देवतास्मरणं विषयस्य उल्लेखः नमस्कारः इति विविधप्रकारः त्रयप्रकारः सामान्यतः उच्यन्ते। अत्र सरस्वतीं नत्वा स, या या देवी सरस्वती तां नत्वा एवं रूपेण तत्र किञ्चित् अन्वयः कर्तव्यः भवति। तत्र इ- अनेन ग्रंथकारेण मंगलाचरण तीन प्रकार के होते। त्रय प्रकाराः स्तुति प्रार्थना वंदना वस्तु निर्देशा इत्यादिकं भवति। तत्र चिन्ता नास्ति। तर्हि अत्र इदं यद् मङ्गलं कृतमस्ति तस्य का प्रतिज्ञा इति अहं करोमि। किं करोमि? लघुसिद्धान्तकौमुदीं करोमि। कीदृशी इयं लघुसिद्धान्तकौमुदी इति किमर्थम् इयं लघुसिद्धान्तकौमुदी क्रियते भो भवता? पाणिनीयप्रवेशाय। अर्थात् पाणिनेः यद् व्याकरणशास्त्रं वर्तते तत्र छात्राणां प्रवेशः भवतु। तदर्थम् इयं लघुसिद्धान्तकौमुदी क्रियते इति तेन प्रतिज्ञातं वर्तते। शुद्धां गुण्यां भवतु, तत्र चिन्ता नास्ति। सर्वादौ संज्ञाप्रकरणम् इति लघुसिद्धान्तकौमुद्याम् एकं प्रकरणं वर्तते। तत्र माहेश्वरसूत्राणि आयान्ति। अस्माभिः सविस्तरं पठितानि सन्ति, परन्तु ग्रन्थे एवं क्रमेण लिखितमस्ति। ऐ उण् ऋलुक् ए ओङ् ऐ औच् हयवरट् लण् यमगणनं झभञ् घडधश् जबगडदश् ख फ छ ठ थ च ट त कपय श श सर अल् इति एवं माहेश्वराणि सूत्राणि सन्ति। अत्र ल वर्णलेखनकाले प्रमादः वर्तते। ल वर्णः एवं न लिख्यते भवतु। तत्र तेषां लेखने किञ्चित् क्लेशः स्यात्, अतः तैः नापि लिखितं स्यात्। अत्र अधः लिखितमस्ति इति माहेश्वराणि सूत्राणि। एतानि माहेश्वराणि सूत्राणि सन्ति अणादिसंज्ञार्थानि। एतेषां सूत्राणां कः उपयोगः इति चेत् अण् इण् उण् इत्यादि संज्ञाः भवन्ति।
ताः संज्ञाः कर्तव्याः तत् प्रयोजनम् अर्थः प्रयोजनम् अण् आदि संज्ञाः अर्थः प्रयोजनं येषां सूत्राणां तानि अणादि संज्ञार्थानि इति एवं रूपेण अत्र उक्तमस्ति। अस्माभिः प्रत्याहारः कथं कर्तव्यः इति आलोचितमस्ति। तस्मात् सर्वादौ अण् इति एव प्रत्याहारः भवितुम् अर्हति। अत्र प्रथमः वर्णः अत्र प्रथमः इत् वर्णः इति द्वयोः मेलनं कुर्मः चेत् अण्। तस्मादत्र अण् इत्यस्य आदौ ग्रहणं कृतम् अण् आदि संज्ञार्थानि। आदिपदेन अण् इक् अच् इति एवं रूपेण विविधाः संज्ञाः अथवा विविध प्रत्याहाराः भविष्यन्ति। येषाम् अन्त्या इतः येषाम् अन्त्याः इतः इति सन्धिच्छेदः स्यात्। येषाम् इत्युक्ते केषां सूत्राणाम् एतानि यानि चतुर्दश सूत्राणि सन्ति तेषाम् अन्ते विद्यमानाः अन्त्याः वर्णाः इत् संज्ञकाः भवन्ति। येषाम् अन्त्या इतः अर्थात् णकारः अत्र ऋलुक् मध्ये ककारः ए ओङ् इति सूत्रस्य अन्ते ङकारः इति एवं प्रत्येकं सूत्रेषु अन्ते विद्यमानाः ये वर्णाः सन्ति तेषाम् इत् इति संज्ञा भवति इति अस्य वाक्यस्य अर्थः। हकारादिष्वकार उच्चारणार्थः हकारादिषु अकारः उच्चारणार्थः अर्थात अ, वर्णमालायाम् अत्र ह य व रट् इति यत् सूत्रं कृतमस्ति तत्र वयं पश्यामः ह इति वर्णोत्तरम् एकः अवर्णः योजितः वर्तते। तद्वत् यकारात् परं सर्वत्र व्यञ्जनानां यत्र यत्र उल्लेखः वर्तते अन्तिमं व्यञ्जनं विहाय अन्यत्र सर्वत्र प्रत्येकं व्यञ्जनेभ्यः परम् एकैकः अकारः योजितः वर्तते। अयं कस्मै प्रयोजनाय किमर्थम् आनीतः तर्हि तत्र उक्तं हकारादिषु अकारः उच्चारणार्थः। यदि एवम् अवर्णः न दीयते तर्हि उच्चारणं कठिनं स्यात्। अतः अत्र उच्चारणं सुकरं भवतु एतदर्थम् अत्र अकारस्य योजनं कृतम्। अन्येषां कुतः न कृतं न कृतं चेत् का समस्या इति विषये आलोचना अस्माभिः तत्र तत्र कृता अस्ति। अत्र लण् मध्ये त्वित् संज्ञकः इति उक्तम्। अत्र किं कृतमस्ति येषाम् अन्त्याः इतः सूत्राणाम् अन्त्यवर्णाः इत् संज्ञकाः सन्ति। ह इति वर्णे यः अदृश्यते अवर्णः ह य व र इत्यत्र सः तु उच्चारणसौकर्याय योजितः वर्तते। परन्तु लण् इति सूत्रे यः लकारात् उत्तरं यः अवर्णः वर्तते सः इत्संज्ञकः अस्ति। अर्थात् सः केवलम् उच्चारणार्थम् आनीतः इति न तस्य भिन्नं किमपि प्रयोजनम् अस्ति। किं तत् इति सर्वादौ तु इत् संज्ञा भवति। इत् संज्ञया तत्र र इति एकः प्रत्याहारः व्याकरणे प्रयुज्यते। तत्र वैयाकरणेषु मतभेदाः सन्ति। अयम् इत् संज्ञकः अस्ति न वा इति विषये मतभेदाः सन्ति। परन्तु अत्र लघुसिद्धान्तकौमुदीकारस्य मतेन अथवा सिद्धान्त वैयाकरण सिद्धान्तकौमुदी भट्टोजिदीक्षितानां तत्र लघुसिद्धान्तकौमुद्यां वरदराजाचार्येण च अत्र अस्य लण् इत्यत्र यः आकारः वर्तते सः इत् संज्ञकः वर्तते इति अङ्गीकृतम् अस्ति। भवतु तर्हि अग्रे किञ्चित् गच्छामः। अग्रिमं सूत्रम् हलन्त्यम् इति अग्रिमं सूत्रं वर्तते। हलन्त्यम् अस्य आकारवृद्धिः कर्तव्या।
आहारवृद्धिः। हलन्त्यम् इति सूत्रे इदं वस्तुतः लघुसिद्धान्तकौमुद्यां प्रथमं सूत्रमस्ति, परन्तु इदं अ, अष्टाध्याय्यां न प्रथमं सूत्रम्। अत्र इयं संख्या लिखिता वर्तते, तया संख्यया किं ज्ञायते? प्रथमाध्यायस्य तृतीयपादस्य तृतीयम् इदं सूत्रम्। तत्र किं लिखितमस्ति? उपदेशेऽन्त्यं हलित् स्यात्। उपदेशे अन्त्यं हल् इत् स्यात्। तर्हि उपदेशः कः इति प्रश्नः उदेति, तस्मात् अधः लिखितमस्ति उपदेश आद्योच्चारणम्। उपदेशः आद्योच्चारणम्। अपि च अत्र यः अर्थः कृतः, अयम् अर्थः वृत्तिः इति उच्यते। इदं सूत्रम् इयं वृत्तिः, अर्थः वृत्तिः। तत्र वयमिदं पश्यामः, हलन्त्यम् इति सूत्रे पदद्वयमस्ति, परन्तु यत्र अर्थः कृतः तत्र उपदेशे अ, इत् स्यात् इति एतानि पदानि अधिकानि दृश्यन्ते। अस्मिन् सूत्रे तु न वर्तन्ते, कुतः आनीतानि भोः इति प्रश्ने सति अत्र उत्तरं दत्तमस्ति। सूत्रेषु अदृष्टं पदं सूत्रान्तरात् अनुवर्तनीयं सर्वत्र। अत्र वृत्तौ यानि पदानि दृश्यन्ते तानि मूलसूत्रे न सन्ति, तर्हि कुतः आगतानि इति चेत् पूर्वसूत्रेभ्यः तानि कुतश्चित् आगतानि सन्ति। सूत्रेषु यत् पदं न दृश्यते परन्तु वृत्तौ दृश्यते, तत् सूत्रान्तरात् अन्यसूत्रात् अनुवर्तनीयम्। तस्य अनुवर्तनं कर्तव्यं, तेन एवं लाभः स्यात्। एवं सर्वत्र कर्तुं शक्यते। तथापि यत्किमपि पदम् आनेतव्यम् एवं नास्ति, तत्रापि नियमाः सन्ति। परन्तु इदम् आयाति यत् हलन्त्यम् इति सूत्रात् पूर्वं यानि सूत्राणि सन्ति ततः एतानि पदानि आगतानि इति अत्र बोद्धव्यम् इति आशयः वर्तते। तर्हि इतः पूर्वम् उपदेशे जनुनासिक इत् इति एकं सूत्रमस्ति, तस्मात् अत्र उपदेशे इत् इति पदद्वयम् आगतं। स्यात् इति अध्याहारः कृतः, किमपि क्रियापदम् आवश्यकं भवति, तस्मात् स्यात् इति क्रियापदम् आगतमस्ति। इदं पूर्वसूत्रात् न आगतम्। एवं रूपेण अत्र अयं विषयः बोद्धव्यः। अग्रे कथम् अस्य अपसारणं करोमि इत्येव नावगम्यते। आकारवर्धनम् इच्छामि। हम्म। तत्परं सूत्रमस्ति अदर्शनं लोपः इति। अदर्शनं लोपः। किमिदम् अदर्शनं? प्रसक्तस्यादर्शनं लोपः इति लिखितमस्ति। प्रसक्तः यत् प्रसक्तं भवति तस्य यदि अदर्शनम् अर्थात् उच्चारणाभावः ग्रहणाभावः क्रियते, तस्य संज्ञा लोपः इति अस्य सूत्रस्य अर्थः वर्तते। अ, तस्य लोपः, यस् तस्य लोपः इति सूत्रस्य अर्थः लिखितो वर्तते। तस्येतो लोपः स्यात्। तस्य इत्यनेन यः इत्संज्ञकः, पूर्वं यस्य इत्संज्ञा कृता, उपदेशे जनुनासिक इत् हलन्त्यम् इति एवं यानि सूत्राणि सन्ति, तत्र तत्र तेन तैः सूत्रैः यस्य यस्य इत्संज्ञा कृता, तत् तेषाम् इत्संज्ञकानां लोपः कर्तव्यः। लोपश्च कः इति चेत् पूर्वसूत्रे उक्तम् अदर्शनं लोपः, ग्रहणाभावः उच्चारणाभावः। तर्हि तस्य इतः लोपः स्यात्। यदि लोपः एव कर्तव्यः, ग्रहणं न कर्तव्यम्, उच्चारणं न कर्तव्यं, तर्हि इत्संज्ञकवर्णाः किमर्थम् आनीताः भोः इति प्रश्नः स्यात्। नैव लेख्यः तर्हि यः मुनिः ते वर्णाः नैव लेख्याः, तर्हि ग्रहणं न भवेत्। भवान् लिखति अस्माभिः ग्रहणं न कर्तव्यम्, अयं प्रश्नः मनसि स्यात्। तदर्थम् अत्र उक्तम् अणादयः अणाद्यर्थाः। इत्संज्ञकवर्णाः तत्र योजिताः सन्ति। तत्र किम् अत्र प्रयोजनम् इति चेत् अण् आदि अर्थाः प्रयोजनानि
अण् इत्यत्र प्रत्याहारः निर्मातव्यः। स च प्रत्याहारः नकारेण सह इत्संज्ञकवर्णेन सह निर्मीयते। अण् इति प्रत्याहारे अणकारः इत्संज्ञकः वर्तते। एवं प्रत्याहार निर्माणार्थम् अस्य उपयोगः वर्तते। तस्मात् निष्प्रयोजनम् इदम् इत्संज्ञक वर्णयोजनं नास्ति, तेषां प्रयोजनं वर्तते। तस्मात् अणादयः अण आदय अर्थात् ऐवुण् इत्यत्र यः ण वर्तते, ऋलुक् इत्यत्र यः क वर्तते इति अणादयः ये वर्णाः सन्ति इत्संज्ञकाः, ते तु ग्रहणाभावः, ग्रहणं न कर्तव्यं चेत् वृथा उच्चारणम् इति न मन्तव्यं, प्रयोजनम् अस्ति। अणादयः अणाद्यर्थाः। अत्र यत् लिखितमस्ति प्रत्याहारसंज्ञाविधायकं सूत्रं, वस्तुतः इदं वाक्यं वरदराजाचार्यस्य नास्ति, तस्मात् तद् अस्माभिः न पठ्यते। आदिरन्तेन सहेता, आदिः अन्तेन इता सहितः, अन्तेन इता सहितः आदिर्मध्यगानां स्वस्य च संज्ञा स्यात्। अत्र अस्य अर्थालोचना तु कृता वर्तते। अत्र इयं पङ्क्तिः वर्तते, अन्त्येन इता सहितः आदिः मध्यगानां स्वस्य च संज्ञा स्यात्। इदं संज्ञाविधायकं सूत्रम्। अत्र कः कस्य संज्ञा भवति तर्हि प्रत्याहारे यः आदिवर्णः भवति सः यदि अन्त्येन इता सह उच्चारितः अस्ति तर्हि अयम् आदि, तादृशः आदिः तम् आदिम् आरभ्य अन्तिमम् इत्थं यावत् ये वर्णाः सन्ति, मध्यगाः सन्ति, तेषाम् एवञ्च सः आदिः स्वस्य च संज्ञा भवति इति अर्थः अत्र भवति। यथा अण् इति अयुण् वर्णानां संज्ञा, यदि अण् इति प्रत्याहारः गृह्यते तर्हि अण् इत्यत्र अ इ उ इति त्रयवर्णाः सन्ति, तेषां संज्ञा भवति। नकारस्य तु गणना अथवा ग्रहणं न कर्तव्यं। तस्मात् अयुण् अयुण् इत्यत्र त्रयः वर्णाः सन्ति। अण् इति प्रत्याहारेण अ इ उ इति एतेषां बोधः भवति। तत्र अ इति आदिः, इ उ इति मध्यगौ, मध्यगाः इति उक्तमस्ति, तर्हि एवं रूपेण अत्र लिखितमस्ति। एवम् अच् हल् अल् इत्यादयः, यथा अण् इत्यत्र तद्वदत्र अच् हल् अल् इति स्थानेषु अपि बोद्धव्यम् भवतु। अग्रे ऊकालो झ्रस्वदीर्घप्लुतः इति ततः परं सूत्रमस्ति। उश्च ऊश्च ऊश्च वः वाङ्कालैव कालो यस्य सोच् क्रमाध्रस्वदीर्घप्लुतसंज्ञः स्यात् स प्रत्येकम् उदात्तादिभेदेन त्रिधा इति अत्र वृत्तौ लिखितमस्ति। अत्र मूलसूत्रे ऊकालः अच् ह्रस्वदीर्घप्लुतः इति अत्र सूत्रे उक्तमस्ति। तर्हि ऊकालः इति किम् इति चेत् तद्विषये अत्र वदति। उश्च ऊश्च ऊश्च वः, अर्थात् वः इति सुलु इति यत् पदं भवति तद् यथा पूर्वम् उक्तं तस्य प्रथमा बहुवचनं सुल्वः भवति। तर्हि केवलं दीर्घः ऊकारः पुल्लिङ्गे तस्य रूपाणि क्रियन्ते, तर्हि वः इति प्रथमा बहुवचनं भवति। ऊः इति प्रथमा एकवचनं स्यात्, बहुवचने तु वः इति। तर्हि इदम् ऊकारस्य प्रथमा बहुवचनम्। अस्य षष्ठी बहुवचनं भवति वाम्, अर्थात् उकाराणाम्। ऊकाराणां कालः उच्चारण यावान् उच्चारणकालः भवति तावान् उच्चारणकालः यस्य अचः भवति सः अच् यदि एकमात्रिकः कालः, अत्र त्रयः उकाराः सन्ति किल, प्रथमः यदि प्रथमः उकारः तस्य कृते यावान् कालः अपेक्षितः तावान् कालः यस्य वर्णस्य कृते अपेक्षितः वर्तते सः ह्रस्वः। अत्र यः द्वितीयः ऊकारः वर्तते तस्य कृते यावान् कालः उच्चारणार्थम् अपेक्षितः स द्विमात्रिकः भवति, तस्य संज्ञा दीर्घः स्यात्। एवञ्च अत्र यः उकारः ऊकारः वर्तते अस्य उच्चारणाय यावान् कालः आवश्यकः तावान् कालः
यस्य स्वरस्य उच्चारणार्थम् अपेक्षितो भवति सः स्वरः प्लुतसंज्ञः स्यात् तदेव अत्र उक्तं सः अच् क्रमात् ह्रस्व दीर्घ प्लुतसंज्ञः स्यात्। अधुना एवं रूपेण एकैकः स्वरः यदि ह्रस्वः दीर्घः प्लुतः वर्तते तर्हि त्रयः भेदाः एकस्य स्वरस्य लब्धाः। सः प्रत्येकम् उदात्तादिभेदेन त्रिधा अर्थात् एकः अवर्णः आ इति त्रयः भेदाः भवन्ति। तत्रापि प्रत्येकम् उदात्तः अनुदात्तः स्वरितः इति त्रयः प्रकाराः सन्ति। तद्विषये सूत्रम् अग्रे वर्तते। उच्चैरुदात्तः नीचैरनुदात्तः समाहारः स्वरितः इति एवं रूपेण अत्र उक्तमस्ति। तर्हि अनुदात्त संज्ञा विधायकम् इदं सूत्रम् अत्र सूत्रविषये किमपि तथा उक्तं नास्ति। सूत्रे अर्थः नैव लिखितः। तर्हि तत्र अन्यैः आचार्यैः अर्थाः दत्ताः सन्ति। तत्र ताल्वादेषु सभागेषु ऊर्ध्वभागे निष्पन्नः अच् उदात्तसंज्ञः स्यात्। ताल्वादेषु सभागेषु अधोभागे निष्पन्नः अच् अनुदात्तसंज्ञः स्यात्। एवञ्च अनुदात्तत्व उदात्तत्वानुदात्तत्व अनुदात्तत्वे वर्णधर्मौ समार्हीयेते यस्मिन् सः अच् स्वरितसंज्ञः स्यात् इति एवं रूपेण वैयाकरणसिद्धान्तकौमुद्यां सूत्राणाम् अर्थाः उक्ताः सन्ति। अत्र वरदराजाचार्येण किमपि न उक्तम्। परन्तु उच्चैरुदात्त इति उदात्तसंज्ञाविधायकं सूत्रं, नीचैरनुदात्तः इति अनुदात्तसंज्ञाविधायकं, समाहारः स्वरितः इति स्वरितसंज्ञाविधायकं सूत्रम् इति एकैकस्यापि यथा ह्रस्वः अकारः वर्तते सः उदात्तः अनुदात्तः स्वरितः। दीर्घः आकारः वर्तते तस्य पुनः उदात्तः अनुदात्तः स्वरितः। प्लुतस्यापि उदात्तः अनुदात्तः स्वरितः इति त्रयः भेदाः भवन्ति। एवं रूपेण आहत्य नववर्णाः, तस्मादत्र लिखितं स नवविधोऽपि इदानीम् एतावता अ इति वर्णस्य नवप्रकाराः जाताः। स नवविधः नवविधाः यस्य सः नवविधः सोऽपि पुनः प्रत्येकम् अनुनासिकत्वानुनासिकत्वाभ्यां द्विधा भवति। तत्र तेषां प्रत्येकं यथा अनुदात्तः अवर्णः अस्ति ह्रस्वः अनुदात्तश्च तर्हि स पुनः अनुनासिकः अपि भवति अननुनासिकः भवति। एवं रूपेण नवसु प्रत्येकं भेदद्वयं भविष्यति। तर्हि आहत्य 18 भेदाः भविष्यन्ति। किमिदम् अनुनासिकत्वम् अनुनासिकत्वं तदर्थम् इदं सूत्रं मुखनासिकावचनोऽनुनासिकः इति सूत्रम् आगतं। तत्र यत् लिखितमस्ति मुखसहितनासिकया उच्चार्यमाणो वर्णः अनुनासिकसंज्ञः स्यात्। मुखेन सह नासिका तर्हि मुखम् अस्ति, मुखेन सह नासिका अपि वर्तते। द्वाभ्यां यः वर्णः उच्चार्यते तस्य अनुनासिक इति संज्ञा भवति। तदित्थम् अ इ वर्णानाम् अधुना एवं रूपेण यदि अ इति वर्णः गृह्यते तर्हि ह्रस्वदीर्घप्लुतः त्रयः भेदाः। ततः परं ह्रस्वस्य पुनः उदात्तः अनुदात्तः स्वरितः दीर्घस्यापि एवं त्रयः नववर्णाः जाताः। पुनः प्रत्येकम् अनुनासिकः अननुनासिकः तर्हि केवलम् अवर्णः यः वर्तते तस्य 18 भेदाः 18 प्रकाराः सन्ति। इ वर्णस्य उ वर्णस्य ऋ वर्णस्य च 18 भेदाः भवन्ति। ल वर्णस्य 12 भेदाः भवन्ति। कुतः इति चेत् अस्य दीर्घः न भवति। ह्रस्वदीर्घप्लुताः तत्र अस्य दीर्घः नैव भवति। ह्रस्वः वर्तते प्लुतः वर्तते। ह्रस्वस्य षड्भेदाः प्लुतस्य षड्भेदाः एवं 12 भेदाः भवन्ति। दीर्घः नास्ति। एचाम् ए ओ ऐ औ इति एतेषामपि प्रत्येकं 12 एव भेदाः। कुतः इति चेत् ए ओ ऐ औ एतेषां वर्णानां ह्रस्वः भेदः ह्रस्वः प्रकारः न भवति। केवलं दीर्घाः सन्ति प्लुताश्च सन्ति। तस्मात् ह्रस्वस्य षड्भेदाः एतेषां न भवन्ति। दीर्घस्य षड्भेदाः प्लुतस्य षड्भेदा इति एवम् आहत्य 12 भेदाः भवन्ति।
तस्मात् येषां द्वादश भेदाः भवन्ति इति अत्र उक्तम् अस्ति। अग्रे तुल्यास्य प्रयत्नं सवर्णम् ताल्वादिस्थानम् आभ्यन्तर प्रयत्नश्च इति एतद्वयं यस्य येन तुल्यं तन्मिथः सवर्णसंज्ञं स्यात् इति। तालु आदिस्थानम् आस्यम् इत्यस्य अर्थः कः कृतः? तालु आदिस्थानं तालु आदिस्थानं प्रयत्नशब्देन किं कृतम्? आभ्यन्तर प्रयत्नः च इति एतद्वयं यस्य वर्णस्य येन तुल्यं भवति सदृशं भवति तद्वर्णजालम अथवा तौ वर्णौ मिथः परस्परं सवर्णसंज्ञकौ भवतः अथवा तद्वर्णजालं परस्परं सवर्णसंज्ञकं भवति इति अस्य सूत्रस्य अर्थः वर्तते। अत्र केषाञ्चित् केषाम् उच्चारणस्थानं किं केषाम् आभ्यन्तरप्रयत्नः कः इति जिज्ञासा जायेत तद्वचनाय अग्रे प्रयत्नः कर्तव्यः भवति। अत्र ऋ लृ वर्णयोः मिथः सावर्ण्यं वाच्यम् केवलं ऋ लृ इति वर्णयोः उच्चारणस्थानं समानं नास्ति तयोः सावर्ण्यं न भवति परन्तु तद् अपेक्षितमस्ति इष्टमस्ति तर्हि तत्र तत् वचनेन साधनीयं तस्मादत्र ऋ लृ वर्णयोर्मिथः सावर्ण्यं वाच्यम् इति अत्र वस्तुतः वार्तिकं तु ऋकार लकारयोः सवर्णविधिः इति एवं रूपेण अस्ति परन्तु तथापि अत्र इदं वार्तिक तदर्थकम् इदं वचनं तस्मात् इदमपि वार्तिकत्वेन गण्यते भवतु। तर्हि अधुना कस्य उच्चारणस्थानं किं कस्य आभ्यन्तरप्रयत्नश्च कः इति अत्र किं ग्रन्थकारेण लिखितं तत्र एवं लिखितमस्ति। अकुह विसर्जनीयानां कण्ठः ईचुयशानां तालु ऋटुरसाणां मूर्धा लुतुलसानां दन्ताः उपूपध्मानीयानाम् ओष्ठौ ञमङणनानां नासिका च एदैतोः कण्ठतालु ओदौतोः कण्ठोष्ठं वकारस्य दन्तोष्ठं जिह्वामूलीयस्य जिह्वामूलं नासिकानुस्वारस्य इति आस्यम् उच्चारणस्थानानि केवलम् आस्यं न अत्र नासिका अपि उक्ता नासिका तु आस्ये मुखे न भवति तस्मात् उच्चारणस्थानानि सन्ति अ कु ह विसर्जनीय इति एतेषाम् उच्चारणस्थानं कण्ठः इ चु यश चु इति च वर्गः एतेषाम् उच्चारणस्थानं तालु अत्र मध्ये मध्ये उच्चारणस्थानम् इति शब्दः योजनीयः भवति अन्यथा एतेषां कण्ठः किम् उच्चारणस्थानम् ऋ टु ऋ ट वर्गः रेफः शकारः एतेषाम् उच्चारणस्थानं मूर्धा लु तु ल स इत्येतेषाम् उच्चारणस्थानं दन्ताः उ पु उपवर्गः उपध्मानीयः ओष्ठौ एतेषाम् उच्चारणस्थानम् ओष्ठौ ञ म ङ ण न एतेषाम् उच्चारणस्थानं नासिका अपि एत् ऐत् एकार ऐकार इति अनयोः कण्ठतालु इति उच्चारणस्थानम् ओकार औकारयोः कण्ठोष्ठम् उच्चारणस्थानम् वकारस्य दन्तोष्ठं वकारस्य दन्तोष्ठम् उच्चारणस्थानं जिह्वामूलीयः कश्चित् वर्णः आयाति तद्विषये किञ्चित् आलोचना अवशिष्टा वर्तते जिह्वामूलीयस्य जिह्वामूलम् अनुस्वारस्य उच्चारणस्थानं नासिका इति अत्र उक्तमस्ति भवतु इतोपि अग्रे अस्मिन् सूत्रे किञ्चिदुक्तमस्ति तद् एवं वर्तते यत्नो द्विधा आभ्यन्तरो बाह्यश्च लघुसिद्धान्तकौमुद्याम् आद्यः पञ्चधा वर्तते वैयाकरणसिद्धान्तकौमुद्याम् अथवा पाणिनिमतेन तु चत्वारः एव भेदाः सन्ति पतञ्जलिमतेन पञ्चभेदाः सन्ति पंच तर्हि के पंचभेदाः स्पृष्ट ईषत् स्पृष्ट ईषद् विवृत विवृत संवृत भेदात् स्पृष्टेषत् स्पृष्टेषद् विवृत विवृत संवृत भेदात् इति एवं रूपेण इयं पंक्तिः वर्तते तत्र स्पृष्टं प्रयत्नं प्रयतनं स्पर्शानाम् इति वस्तुतः तत्र लिखितमस्ति पृष्ठं प्रयतनम् अनेन ग्रन्थकारेण प्रमादात् प्रयत्नम् इति लिखितं तन्न प्रयतनम् इति अपेक्षितमस्ति ईषत् स्पृष्टम् अन्तःस्थानाम् ईषद् विवृतम् ऊष्मणां विवृतं स्वराणां ह्रस्वस्यावर्णस्य प्रयोगे संवृतं प्रक्रियादशायां तु विवृतमेव बाह्यप्रयत्नस्त्वेकादशधा बाह्यप्रयत्नः तु एकादश प्रकारकः
विवारः संवारः श्वासो श्वासो नादो घोषो घोषोऽल्पप्राणो महाप्राण उदात्तोऽनुदात्तस्वरितश्चेति। आलोचना तु सविस्तरं कृता वर्तते, तस्मात् अत्र तथा वक्तव्यं नास्ति। तर्हि के विवाराः? तर्हि खरो विवाराः श्वासाः अघोषाश्च, हषः संवाराः नादाः घोषाश्च, वर्गाणां प्रथम तृतीय पंचमाः यणश्च अल्पप्राणाः, वर्गाणां द्वितीय चतुर्थौ शलश्च महाप्राणाः, कादयो मावसानाः स्पर्शाः यणोऽन्तस्थाः शल ऊष्माणः अचस्वराः इति एवं रूपेण अत्र एतद्विषये उक्तमस्ति। कः जिह्वामूलीयः, कः उपध्मान्यः, कश्च अनुसारः, कश्च विसर्गः इति एतद् अत्र वचनं वर्तते।